जय गुरु जी महाराज। जितेंद्र पंत अंकल, जो गुरु जी की ओल्ड संगत है, उन्होंने मल्टीलिंगल ग्रुप के सुरेश वासन अंकल जी को 3 जनवरी 2021 में एक कुछ गुरु जी के ऊपर लिख कर दिया था, तो जिसको कि 30 भाषाओं में कन्वर्ट हो चुका है। तो उसी को मैं संस्कृत भाषा में पढ़ रही हूँ। संगत जी, मेरे पढ़ने में कोई भूल चूक हो जाए तो क्षमा करें। जय गुरु जी महाराज। गुरु जी को नमन। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा, गुरु साक्षात् परम ब्रह्मा, तस्मै श्री गुरुवे नमः। अस्मिन् ब्रह्मांडे परमात्मा एव स्वभक्तैः सह अंतरंग रूपेण संयुक्ति तथैव च तस्य उपासका स्वशिष्यैः सह संयुक्ता भवन्ति। यद्यपि सर्वे जनाः गुरुवान् सम्यक् जानन्ति, तथापि वयं तेषां विषये जानामि। एव प्रतीयते ज्ञानं तेषाम् अभिलाषा अनुसारम् एव भवति। आध्यात्मिक विषयाः सामान्य जिज्ञासाभ्याः उल्लिखिताः न सन्ति, यथा आध्यात्मिकता केवलं चर्चा विषयका न अस्ति। वस्तुतः इयम् अति गूढ़ा अस्ति, याम् अवगन्तुम् उद्यमे सतत परिश्रमः च उपेक्षणीयो। गुरुवर्याणां जीवनगाथायाः विषये एतावत् सीमित ज्ञानम् अस्ति यत् तत् केवलं रूपरेखा इति कथयितुं शक्यते। या रूपरेखा अस्माकं समक्षे वर्तते सा पूर्णविश्वसनीया अस्ति वा न वा एतदीये न सत्यापितम्। यतः किंचित् कालान्तरं स्मृतिस्था घटना पूर्णरूपेण विश्वसनीया न भवति। प्रसंगा कथायां परिवर्तन्ते। कथा च लोककथानाम् आकारं गृह्णन्ति। गुरुवर्याः दिव्यज्योतिस्वरूपाः आसन्, ये शां प्रादुर्भावयतु पंचशदुत्तर नवशतोत्तर सहस्त्रमे ख्रीस्ताब्दे जुलाई मासस्य सप्ततारिकायां पंजाब राज्यस्य मलेरकोटला प्रान्तस्य डुगरी ग्रामे अभवत्। पंजाब राज्यं सदैव सिख गुरूणां पुण्यस्थली आसीत्, या तेषां वास्तविकतां ज्ञापयन्ति। ये शिव इति आसन् सन्ति च, येषां व्यक्तित्व तेषां नीलकण्ठत्वेन हस्तगतसर्पत्वेन च दृष्टिपथम् आयाति। एतदपि सत्यं यत् एतादृशं रूपं कतिपयशिष्यैः अपि अवलोकितम्। गुरुवर्या जालंधर, चंडीगढ़, पंचकुला, दिल्ली इत्यादि स्थानेषु वसन्नः। सत्संग रूपी नदी च पवित्र गंगा इव भौतिकवादेन तप्तेषु प्रदेशेषु प्रवहन्ति स्म। एतानि एव तानि स्थानानि आसन् यत्र न केवलम् उत्तर भारतः अपितु सम्पूर्ण विश्वतः श्रद्धालुजनाः तेषाम् आशीर्वाद ग्रहीतुम् आगच्छन्ति स्म। गुरुवर्याणां सत्संगेषु वितरणयोग्याः च लंगर प्रसादः
तेषाम् आशीर्वादेन सम्पन्ना आसन्। तेषां सत्सङ्गेषु भेदभावः नासन्। उच्चवर्गीय निम्नवर्गीयाः वा स्याः सम्पन्नाः वा स्युः स्वदेशीयाः विदेशीयाः वा स्युः सर्वे अपि समानरूपेण एव उपस्थिताः भवन्ति स्म। तेभ्यः दिव्यता परिपूर्णेभ्यः सर्वे श्रद्धालुजनः समरूपा आसन्। गुरुवर्यः च स्वभक्तान् एतान् एव परम्परां पालयत् आदिश्यति स्म। ते स्वभक्तान् अकथयन् यत् शङ्काभ्यः उत्पन्ना निरर्थका अन्धपरम्पराः निराधारपरम्पराः च व्यक्तव्याः। डुग्रीग्रामः कृषिप्रधानः आसीत्। गुरुवर्यः च बाल्यकालात् तस्मिन्नेव वातावरणे व्यतीतः। तेषां पितरः कथयन्ति स्म यत् तेषां कनिष्ठपुत्रः यथावसरं कृषिकार्ये तेषां सहायतां करोति स्म। यदापि एवं भवति स्म तदा तेषां क्षेत्रस्य सस्यम् अन्यक्षेत्रेभ्यः बहुगुणं भवति स्म। गुरुवर्यः प्रायः समीपस्थे संत सेवादास महाभागानाम् आश्रमे समयं यापयन्ति स्म। तेषां पारिवारिकजनाः इच्छन्ति स्म यत् गुरुवर्यः अध्ययनेन उन्मुखा भवेयुः। तेषाम् अध्यात्मिक प्रवृत्ति अवरोध तेषाम् आध्यात्मिक प्रवृत्तिम् अवरोधं गुरुवरान् यदा कदा कक्षे दृष्टिबन्धान् कुर्वन्ति स्म। तथापि गुरुवर्यः संत सेवादासस्य आश्रमे सत्सङ्गितं कुर्वन्ति स्म। तत्र च बहुसङ्ख्यां शिष्याः आगच्छन्ति स्म। भविष्ये दृष्टारः संत महाभागाः जनान् सावधानं कुर्वन्ति स्म यत् गुरुवर्यः एकाकिनः वसेयुः, यतो हि ते त्रिलोकपति इति आसन्। एतेषां शब्दानां महत्ता यत् गुरुवर्यः त्रिलोकीनाथः सन्ति। तेषां बाल्यकाले बहुदशकोपरन्ते वा ज्ञाता यदा तेषां भक्तसङ्ख्या वृद्धिं प्राप्तवती। देवत्वं कदापि गूढं न भवति। यथा कष्टनिवारणं तु तस्य प्रवृत्ति एव अस्ति। तेषां बाल्यकालस्य दृष्टानुसारं तेषां सहपाठिनः लेखनी परीक्षायाः पूर्वमेव त्रुटिवर्ती। गुरुवर्यः सहपाठिने स्वलेखनीं दत्तवन्तः येन केन परीक्षा पूरिता। गुरुवर्यः च त्रुटिलेखन्या एव उत्तराणि लिखितवन्तः। किञ्चित् कालानन्तरं गुरुवर्यः लौकिक संसारे स्वाध्यात्मिक यात्रायै गृहं त्यक्तवन्तः। ते प्रायः कस्यचित् परिचितस्य गृहे प्रकटयन्ति स्म। कतिपयदिनानि यावत् निवसन्ति स्म तथा च कुत्रापि यान्ति स्म अथवा बहुदिनानि यावत् लुप्तवन्ति स्म। तेषां पितरौ अवगतवन्तौ यत् तयोः पुत्रः साधारणपुरुषः नास्ति। तेषां मातृचरणाः तान् गुरुजी इत्येव सम्बोधयन्ति स्म। सत्सङ्गेषु च तान् प्रणमन्ति स्म। यदि कापि भक्ता निर्भया भूत्वा तेषां
अभिधानं प्रयच्छति स्म तदा गुरुवर्या तस्मै सार्गर्भितम् उत्तरयच्छति स्म यत् महापुरुषाणां नामानि न अवर्तन्त। अनेन कथनेन ज्ञायते यत् ते ब्रह्मणि एव लीला आसन्। एतदर्थ स्वस्तित्वं प्रभो भिन्न न मन्यते स्म, उभो अभिन्नो एव आस्ताम्। नाम्नः कृतस्या भिन्नताया आवश्यकता आसीत्, सा तु लुप्ता जाता। साकार मानव शरीरे भूते अपि ते व्यक्तित्वविहीनः अंतर्यामिनः च आसन्। कालान्तरे गुरुवर्यः मनुष्याणां दुःखनिवारणे एव संलग्नः जाता। जना महत्संख्यायां स्वसमस्याभ्यः मुक्तये गुरुवर्यां पार्श्वे आगच्छन्ति। अधिकांशतः समस्या आर्थिक्याः, पारिवारिक्याः, वैवाहिक्याः, कर्मजनित रोगेण च संबन्धिन्यः भवन्ति स्म। शीघ्रमेव तेषां ख्यातिः सम्पूर्ण पंजाब राज्ये विस्तृतः सञ्जातः। जनाः च अधुना तान् अन्वेषतिवन्तः। गुरुवर्याः सदैव कथयन्ति स्म तत्त्वज्ञानं तु कापि न अपेक्षते। ते तु दिव्यतायाः मूर्तरूपा आसन्। इच्छन्ति स्म च यत् जनाः तेषां समीपे प्रेम्णे एव आगच्छेयुः, केवलं प्रेम्णे एव आगच्छेयुः। ते नम्रतापूर्वक समर्पित प्रेम्णः अकल्पनीय असंभवानि च वस्तूनि प्रदानि सक्षमः आसन्। इच्छन्ति दातारा आसन्। तेषां का अपि आशा न अस्ति, नैव च ते केभ्यश्चित् किमपि गृहीतवन्तः। गुरुवर्याणां कक्षाया विद्यार्थिभ्यः एषः महत्वपूर्ण घटना नवीना न अस्ति। विद्यार्थिनां मते गुरुवर्या परीक्षायां प्रश्नान् परीक्षाया जानन्ति स्म। अध्यापक जनाः गुरुवर्याणां सहसा किञ्चित् काल पर्यन्तम् अंतर्ध्यानस्य घटनाभिः सदैव विस्मिता वर्तन्ते स्म। पितृचरणानाम् इच्छापूर्तये गुरुवर्याः अध्ययनं कुर्वन्ति स्म। पितृचरणाम् इच्छन्ति स्म यत् तेषां पुत्रः MA इति उपाधिना विभूषितः भवेत्। गुरुवर्या आङ्ग्लभाषायाम् अर्थशास्त्रे च स्नातकोत्तर परीक्षा उत्तीर्णवन्तः। कः गुरु कः शिष्य माण्डूक्योपनिषद इत्यादि वर्णित कथया एतयोः सम्बन्धः स्पष्टः कृतः। द्वौ पक्षिणौ ये च अविभाज्ये मित्रे स्तः समाने वृक्षे विराजमानौ स्तः तयोः एकातस्य वृक्षस्य फलानि अस्ति, परन्तु अन्या दर्शने बहु तेजस्वी प्रतीयते। स च न खादन् केवलम् अपरं पश्यति। एका पक्षी पक्षान् सफालयन् एक शाखायातः अन्य शाखायां कूर्दनः फलाकृष्टः तत्सुगन्धमुग्धः स्वचञ्चू परितः चालयति। अम्लानि मधुराणि द्विप्रकारः फलानि घृणालोभं च अनुभवति, परन्तु सा फलानां खादने व्यस्ता अस्ति। ते कथयन्ति स्म यत् सर्वे
ईश्वरम् एव आधार आराध्यनुः सर्वे धर्मा समानाः सन्ति तेषां च मूलम् एकमेव अस्ति परमेश्वरः एकः अस्ति मानवतायाः च स्वरूपं विश्वबन्धुत्वम् अस्ति अतः अनेन तर्केण जात्याधारितः मत आधारितः च भेदा न संभवति ते ज्योतिष आधारितान् अज्ञानता आधारितान् च उपायान् न स्वीकुर्वन्ति स्म ते कर्म समाप्त कृतये स्वभक्तानां सहायं कुर्वन्ति स्म एवं जानपि यत् तेषां कृतयः तेषां शरीरस्य कृते तेषां च अनुयायिनां कृते संगत इति भक्तानां सभा सर्वोच्च आसीत् प्रत्यर्थे तेषां स्वानुभवैः भव्या केवलम् इयती अभिलाषा आसीत् यत् अनुयायिनः सत्पथम् आचरेयुः किमपि न निन्देयुः सर्वेषां सहायका भवेयुः किमपि न हिंसेयुः निस्वार्थ जीवात्मनः स्वरूपं दर्शयन्ति स्म निस्सार्य जीवात्मा स्वरूपं दर्शयन्ति स्म तान् सदा सुकर्मणि सदाचारान् च आचर्यन्तः अध्यात्ममार्गम् आचरितुम् अपि प्रेरयन्ति स्म ते भक्तेषु संपूर्ण समर्पणम् अप्रतिबिम्बितान् च अपि अनिवार्यरूपेण स्म शिवं कृतम् इति गुरुवर्या कथयन्ति स्म भक्ता च सदैव तेषाम् आशीर्वादं प्राप्नुवन्ति स्म एकदा ते स्वभक्तान् अवाबोध्यन् यत् तेषाम् आशीर्वादः न केवलम् एतत् जन्मे आसन् प्रत्युत आत्मबोधा प्राप्तये अपि आसन् गुरुवर्या कदापि किमपि न प्रवाचयन् ते सदा व्यवहारिका आध्यात्मिकताया कर्तारः आसन् यथा ते प्रायः कथयन्ति स्म तेषां सन्देशः तेषां शब्दमाध्यमे प्रसारितः ये तेषां सभास्था भक्ता हार्दिकम् आनन्दं प्राप्नुवन्ति स्म अतः गुरु शिष्यो पवित्र संबंध संप्राप्तो तेषां सन्देशः भक्ते सार्वजनिक रूपेण निजी रूपेण वा ग्रह्यन्ते स्म एषा पावन संबंधा परस्पर संबंधस्य मूलाधारा आसीत् ते भक्तानां जीवन स्तरम् इयत् उन्नयन्ति स्म यत्र सुखस्य आपूर्ति शान्ति च सुलभा भवन्ति स्म शब्दा मार्गदर्शकाः भवन्ति स्म ये न केवलम् अनुयायिनां वास्तविक लक्ष्यं बोधयन्ति स्म ते अनुयायिनं तस्य वर्तमान स्थितिम् अपि अवबोधयन्ति स्म सप्तोत्तर द्विसहस्रमे ख्रीस्ताब्दे शिष्याणां प्रियाः गुरुवर्या सदैव स्थल पद्मम् इव सुगन्धितं शरीरं त्यक्तवन्तः गुरुवर्याणां देहावसानः अनुयायिनां कृते शिक्षा एव आसीत् येन गुरुवर्या अनुयायिनः ज्ञापितवन्तः यतं जीवनं क्षणभङ्गुरम् एव अस्ति येन प्रकारेण ते प्रयाणं कृतवन्तः
ते इमं पाठं सर्वेषां मानसपटले स्थायिरूपेण अंकितवन्तः। अतिसुन्दरोदयानस्थं सर्वमनमोहकं पवित्रं बृहद्देवालयं तेषाम् आध्यात्मिकोपनिधि अस्ति। अहो अद्वितीयम् एतत् यत् पृथ्वी स्थित स्वर्ग इति कथ्यते। इदम् एतावत् शक्तिशाली अस्ति यत् आशीर्वाद ग्रहणाय तस्मात् निकटात् एव गमनं पर्याप्तम् अस्ति। स्थिर पक्षी स्वस्थानात् अपरं पश्यति। स्थिर पक्षिणः दृष्टि तादृशी एव एकाग्रचित्ता लीना च अस्ति यादृशी अपरस्य क्षुधा। पक्षिणो यस्मिन् वृक्षे आसीनो स्था सा जीवनस्य अस्तित्वस्य वृक्षा अस्ति। पक्षिणो क्रमशः स्थूल शरीरस्य सूक्ष्म शरीरस्य च द्वयोतकोः स्तः। प्राणी आत्मानं स्वभौतिक शरीरेण जानाति सदा च मनोरंजनं कुर्वन् जीवति। सूक्ष्म शरीरम अर्थात ओजस्वी पक्षी केवलं दर्शकः अस्ति। सा अपरचटकस्य उत्तेजित कर्म तस्मात् च उत्पेन सुख दुखे पश्यति। यदा सा पक्षी मायावी भी अनुभवे तृप्तयति सा अन्यान् पक्षिणः पश्यति स्वसूक्ष्म रूपं पश्यति। एषरेव सा समयः अस्ति यदा अदृश्य गुरु अनुयायिनः सह सम्बन्धः भवति। यदा गुरुवर्यः बाह्य वास्तविकतायाः रूपं गृहीत्वा प्रकटयन्ति। अस्मत्कृते स्वकीयस्य समर्पणं सहजं भवति। वयं भावं कल्पना इति कथयितुं न शक्नुमः। यद्यपि सा कियती अपि प्रकाशमाना कथं न भवेत्। गुरोवेशे साक्षात् परमेश्वरः अस्मान् अवधातुं संसार मोह माया बन्धनात् मोचितुम् आयाति। ते अस्मत् सुषुप्तावस्थायाः अस्मान् जागृतयन्ति। ते निर्णयन्ति यत् वयं ते साकं भक्तिभावस्य सम्बन्धं कर्तुं शक्नुमः। एतेन भक्तिसम्बन्धे वयं शनैः शनैः फलभक्षणस्य क्रियां त्यजाम। वयम् आज्ञापालनम् अनुशासनं च शिक्षामहे। वयं धैर्यस्य दयाया च मूल्यं ज्ञातुं शक्नुमः। अस्मासु विश्वासः श्रद्धाभावः च उत्पद्यन्ते। अन्ततः वयं गुरुसमर्पणं कुर्वन्तु शक्नुमः। तेन च माध्यमेन साक्षात् ब्रह्मणि स्वकीयम् आत्मानं समर्पयामः। स्वजीवने क्रियमाणेषु कर्मसु गुरोः परमेश्वरस्य च अनुकम्पा अनुभूयते। अस्माकम् अनुभवेषु कश्चित् अवरोधः न भवति। कतिपयानि वस्तूनि कतिपयाश्च जनाः अस्मत् वियुक्ताः भवन्ति। सर्वे मनुष्याणां समानता अस्माकं सम्बन्धानाम् आधारः भवति। वयं तस्मिन् संसारे प्रविशामः यत्र कामनायाः कश्चित् अवकाशः नास्ति। संतुष्टि निरर्थका अस्ति। यत्र केवलं गुरोः उपस्थितिः सर्वाधिक महत्वपूर्णा अस्ति।
गुरु सर्वेषां शिष्याणाम् अंतरात्मा अस्ति। गुरु तु तत् दर्पणम् अस्ति यस्मिन् स्वच्छायां दृष्ट्वा अनुयायी स्वयं जानाति। परन्तु अस्मात् ज्ञानात् अथवा अंतर्गतस्य गुरो निकटागमनस्य पूर्व शिष्या स्वयं बाह्ये प्रस्फुटनम् अत्यापेक्ष्यते। यतो हि वयं बहुजनेभ्यः स्वकर्मणां फलं भुञ्जाना स्म। आत्मज्ञानं सरलं नास्ति। वयम् आत्मज्ञानस्य एतावन्तः अभ्यस्तः भूतवन्तः यत् आन्तरिक सत्यताम् अवगतुः। प्रोत्साहनाय वयम् एकं बाह्य माध्यमम् अपेक्षामहे। एषैव गुरुकृपा अस्ति। गुरो तस्य च कृपाया कः अपि भेदः नास्ति। कृपा इत्येतद् गुरोः विशिष्टलक्षणम् अस्ति। एव च सर्वविशेषतः निष्कामतः निडरता सर्वज्ञानी सर्वविद्यमानत्वम् इत्यादयः गुरुप्रदत्ता सन्ति। वस्तुतः गुरु ईश्वरः अस्ति। या भवतां समीपे आगच्छति सा एव भवतां निजेष्टः प्रियमित्रः हृदयः सारः सर्वोच्चस्य स्वाभिमानस्य आन्तरिक वास्तविकता अस्ति। भवतां गुरु भवतं ध्यानेन पश्यति। एतावतया दयादृष्ट्या यत् भवान् स्वयमेव तम् आदरं प्रदातुं बाध्यः भवति। एषा प्रेम्णः नियमः अस्ति। एतावतीम् अवस्था प्राप्तुं यद्यपि कतिपयानि जन्मानि अपेक्ष्यन्ते, किन्तु अत्र गुरु स्पष्टतया दर्शनीया तुरीयावस्था प्राप्ति निश्चिता अस्ति। ईदृशम् अगाध प्रेम एव भक्ति अस्ति। जीवने दैनिक संकल्प विकल्पानां समस्यानां च निवारणाय गुरो पूर्ण विश्वासः विद्यते। वयं गुरुं पितरो इव मन्यामहे। वयं गुरुम् इत्थम् अनुरज्यामः यथा अस्मान् अतिरिच्य गुरु कः अपि प्रेमी नास्ति। अस्य सम्बन्धस्य एकमेव प्रयोजनम् अस्ति, तत् च आत्मबोधः इति। समुचित समाधानाभावात् वयं गुरुम् उपगच्छामः यदा कदा च भावुक कामनाभिः सह। गुरु अस्मान् ताभ्यां कामना उदारयति। गुरु मानव रूपेण सरलतः ज्ञातव्यः। यदि गुरो व्यक्तित्वं विद्यते तर्हि प्रेम्णः समर्पणम् अपि सहजम् अस्ति। गुरो भाषा मौनं च सुज्ञेयम्, परन्तु अस्तित्वस्य भाषा मौनं च अति दुर्ज्ञेयम्। निश्चित रूपेण परम शनैः शनैः गुरु अस्मान् सज्जीकरोति। इयम् अति मनमोहका यात्रा अस्ति। परमात्मा स्वयमेव गुरुरूपं धारयित्वा अवतरति। अस्माकं च आत्मानं स्वान्तर्गते नयति। गुरु शिष्ययोः सम्बन्धः द्वयोः व्यक्तयोः सम्बन्धः तावत् भवति यावत् व्यक्तित्वे द्वये स्तः। गुरुणा सह
समन्वितो भवति तदा इतं भिन्नत्वं विलीयते। नदया प्रवहमाणं जलं घटे च स्थापित जलम उभो समाने वर्तते। तत्पश्चात् च भेदा समाप्नोति यदा घटस्य जलं नदया क्षिप्तये। पक्षी स्वभावनान्भिज्ञः भवति। सा एतावत् न जानाति यत् तस्य पार्श्वे पक्षा न सन्ति। सा मुक्ते यात्रये अपि न चिन्तयति। सा चिन्तयति यत् फल भक्षणमेव सर्वाधिक महत्वपूर्णम् अस्ति। तस्य जन्म केवलं फल भोक्तुम् एव अभवत्। गुरो अनुकंपाया यदा कदा सा तत् स्वमित्रं पश्यति यत् न खादन् अपि सन्तुष्टा अस्ति, तदा सा चिन्तयितुम् आरभते। सा स्वपक्षानां विषये जानाति। मित्रकृपया यदा सा मित्रे एव आत्मज्ञानम् आभासते, सः उत्पन्नविषये चिन्तयति। अकस्मात् एव एकस्मिन् दिवसे सा उत्पत्तितुं समर्थो भवति। यद्यपि सम्पूर्ण क्रमः रूपात्मक प्रकारेण कतिपये वाक्यैः श्रोतुं शक्यते, अस्यां प्रक्रियायाम् अनेकानि जन्मानि लगन्ति। अस्यां प्रतिक्रियायां सुन्दरतमा गुरो अद्भुत प्रतिबद्धता अस्ति, यस्यां सः समये समये भक्तान् ईदृशेभ्यः बन्धनेभ्यः त्रायते। येषु बन्धनेषु भक्तस्य आपत् न प्रायः निश्चिता अस्ति। गुरु तदैव हस्तक्षेपं करोति यदा शिष्यं विपद्यते, यदा शिष्यः कर्मणाम् आपतति। गुरु अनुयायिनः त्राणाय स्वकीयम् असीम शक्तिं व्ययति। एतादृशः शिष्यः गुरुप्रति कृतज्ञः भवति। एक प्रकारेण गुरु शिष्यस्य आत्मनं तमेव प्रत्यागच्छति। अयं तु श्रेष्ठ उपहारः अस्ति। गुरो अप्रतिबन्धित प्रेम्णः पूरकः अनुयायी पुनरपि शठं समाचरति। कारणम् अन्वेक्ष्यते। तस्य कृते इदम् अवबोधनं कृच्छं भवति यत् गुरु तस्य जीवनं कथम् एव परिवर्तमाना अस्ति। एतावत् न्यूनं नास्ति। गुरु सर्वशिष्यान् विभिन्न प्रकारेण व्यवहरेत्। सा सर्वान् समदृष्ट्या अवश्यं परीक्ष्यते। परं यदा अस्माकं परीक्षणस्य अभ्यासस्य च विषयः उदयति, अस्माकम् आत्मज्ञानस्य यात्राया मनोस्थिते कर्मणः च भिन्नरूपाणाम् आकलनम् आवश्यकं भवति। भवते शक्तिप्रदात मिष्ठान्नं मधुमेहस्य रोगिणे विषयम् अस्ति। एकाकी गुरु एव इदं जानाति यत् कस्मै की उचितम् अस्ति। इदम् अस्माकं सौभाग्यम् अस्ति यत् अस्मान् गुरु प्रति नयति। परं पुनः वयं गुरुम् अतिक्रम्य तम् उपेक्ष्यामहे। वयं स्वान्
अवांछनीयायां हास्यास्पदायां प्रायाच मूर्खतायां च परिस्थितौ पातयामः। वयम् एकस्मिन् सर्कस इत्यस्मिन् स्थित्वा स्वभूमिकाम् आचरामः। यदा च गुरुः आगम्य अस्मान् निवर्तयन्ति तदा वयं तत्रैव स्थातुम् इच्छामः। वयं स्वपिञ्जेभ्यः रोचामहे। वयं स्वसम्बन्धं स्थायिनं मन्यामहे। तस्मिन्नेव वयं क्लिश्यामहे। अतः वयं केवलमात्रं स्वमुक्ति स्थगामः। किन्तु यदा अस्माकं सांसारिकानुभवः वास्तविकतया सह अस्मान् परिचितवन्ति, अस्मासु रुचे भ्रमस्य च उत्पत्ति भवति, अस्माकम् अनुभवनी फलं पक्वतां याति, तदा वयं मायायाः शुष्कघासात् स्वशिरः उन्माम् अन्वेक्षामहे च। यदि वयं गुरुकथित पथि चालम् तथा वयं शीघ्रमेव अवगच्छामः यत् वयम् अस्यां धारायाः कामुकेन्द्रियाणां पिपासा निवारणाय सांसारिक मनोकामनानां च पूर्तये न आगतवन्तः। गुरुवर्याः संसारस्य निरर्थकतया सह अस्मान् परिचितवन्ति। एतत् सर्वं मोहमाया जालम् अस्ति। तत् वयं संसारस्य लोभं त्यजामः। वयम् आभासमहे यत् अस्य पुरस्काराः दण्डाः च अर्थहीनाः सन्ति। एते तु सर्वेभ्यः दीयते येषाम् अस्तित्वम् एव नास्ति। वयं जानामि यत् सुख-दुःखे सर्वघटनाक्रमः च समयस्य व्यवहारेण सह आगच्छन्ति। यात्राणाम् ईदृशा का अपि नास्ति यस्य ग्रहणम् आवश्यकम् अस्ति। इति समाप्तः। जय गुरुजी, शुक्राना गुरुजी। कोई त्रुटि हो गई हो संगत जी तो क्षमा करें, गुरु महाराज जी क्षमा करें।